तप्तं वयमेव तप्तः कालो न यात वयमेव याता तृष्णा न जीर्णा वयमेव जीर्णा। येषां न विद्या न तपो न दानं न ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूता मनुष्यरूपेण मृगाश्चरन्ति। कुरङ्गमातङ्गपतङ्गभृङ्ग मीनाता पञ्चभिरेव पञ्च एकः प्रमादे स कथं न हन्यात् यः सेवति पञ्चभिरेव पञ्च। परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकारार्थमिदं शरीरम्। आहारनिद्रा भयमेथुनं च सामान्यमेतत् पशुभिः नराणां धर्मो हि तेषामधिको विशेषो धर्मेण हीना हि पशुभिः समानः।